भविष्यपुराणम् उत्तरपर्व द्व्यशीतितमोऽध्यायः सुकृत द्वादशी व्रत माहात्म्यवर्णनम्। युधिष्ठिर उवाच यन्नत्तापाय वैपुंसां भवत्याम् उष्मीकं कृतं तदपापाय भवति तदा चक्ष्व यदुत्तम उपवास प्रभावं वै कृष्णाराधनकाङ्क्षिणां कथयेह महाबाहो नैव तृप्यामि जल्पतः। श्रीकृष्ण उवाच श्रूयतां पार्थ यत्पृष्टाः कौतुकाद्भवता वयम् आमुष्मिकं न तापाय प्रतापाय च जायते उपोषित प्रभावं च कृष्णाराधनकाङ्क्षिणां कथयामि यथावृत्तं पूर्वमेव नरोत्तम। वैदिशं नाम नगरं प्रख्यातं नृपसत्तम तत्र वैश्यो भवत्पूर्वं क्षीरभद्र इति श्रुतः। भार्यया मातृदुहिता पुत्रपौत्रैः समन्वितः प्रभूत भृत्यवर्गश्च बहु व्यापारकारकः पुत्रपौत्रादिभरणे व्यासक्तेर्मतिरेव च परलोकं प्रति मतिस्तस्य नासीत् कदाचन। चकाराणुदीनं सोऽथ न्यायान्यायैर्धनार्जनं सर्वत्रान्यत्र निःस्नेहः पुत्रस्नेहपरिप्लुतः न जुहोत्युदीते काले न ददात्यति तृष्णया बभूव चोद्यमस्तस्य पुत्रादिभरणे परः। नित्यनैमित्तिकानां च हानिं चक्रे स्वकर्मणां तृष्णाभिभूतो राजेन्द्र स्ववर्गभरणोज्जितः कालेन गच्छतासोऽथ मृतो विन्ध्याटवीतटे यातनादेह भृत्प्रेतो ग्रीष्मकाले भवन् नृप। तं ददर्श महाभागो दिव्ययानसमन्वितः वेदवेदाङ्गविद्वेषी विपीतो नाम वै द्विजः भास्करस्य शुभैर्दीप्तैर्दहन्तमतिदारुणैः प्रतप्तवालुकामध्ये तृषार्तं चातिपीडितं क्षामकण्ठं शुष्कास्यं ततोद्वृत्तविलोचनं निष्क्रान्तजिह्वमङ्गेषु विस्फोटैः सर्वतश्चितम् निःश्वासाय सखेदेन विह्वलं पीडितोदरं निजेन कर्मणा बद्धम् असमर्थं प्रसर्पणे यतादृशमथो दृष्ट्वा गर्दभेयो महान् ऋषिः विपीतप्राह राजेन्द्र कारुण्यभरितं वचः जानन्नपि यथा प्राप्तं तस्यानुष्ठानजं फलं जन्तुस्तस्योपकाराय सर्वतोऽह्लादयन्निव। विपीतवाच अधः सूर्यांशुभिस्तप्तैर्बहुभिः पथे पांशुभिः उपर्यर्ककरैस्तीक्ष्णैस्तृषावात निपीडितम् अन्यत्
अन्यस्तत्राणकैर्घोरैर् अवेशह्यै सुदारुणैः कथयेह यथा तत्त्वम् एकाकी दह्यसे कथम् तस्यैतद्वचनं श्रुत्वा विपीतस्य स वेदनः वेदनार्थ उवाचेदं कृच्छ्रादुच्छुस्य मन्दकम् वीरभद्र उवाच ब्रह्मन्नालोचितं पूर्वं कथमन्ते भविष्यति अशाश्वते शाश्वतधीस्तेन दह्यामि दुर्मतिः अशाश्वते शाश्वतधीस्तेन दह्यामि दुर्मतिः इदं करिष्याम् अपरं त्विदं कृत्वा त्विदं पुनः इति च शतमारूढस्तेन दह्यामि दुर्मतिः शीतोष्णवर्षादिभवं लोभात् सोढं मया शुभं तदेव हि न धर्मार्थं तेन दह्यामि दुर्मतिः पितृदेवमनुप्याणामदत्त्वा यापीता हि ये ते गता नापि वर्तन्त दह्यामि एकोऽत्र दुर्मतिः पुत्रक्षेत्रकलत्रेषु ममत्वाहृतचेतसा बह्वसाधुकृतं कर्म तेन दह्यामि दुर्मतिः मृते मयि धने तस्मिन्नन्यायोपार्जिते सदा रूपवन्तोऽभिवर्तन्ते दह्यामि एकोऽत्र दुर्मतिः न मया पूजिता गेहान् निर्गता द्विजसत्तमाः स्ववर्गमिह कामेन तेन दह्याम्यहं मतिः यन्मे न पूजिता देवाः कुटुम्बं पोषितं परम् एकाकी तत्र दह्यामि सुतास्तेऽन्यतो गताः नित्यं नैमित्तिकं कर्म पूर्वेषां चैव नोकृतम् एकाकी तेन दह्यामि गतस्ते फलभोगिनः दारापुत्राश्च भृत्याश्च पापबुद्ध्या मया भृताः एकाकी तेन दह्यामि गतास्ते फलभोगिनः दारापुत्राश्च भृत्यार्थे मया न्यायार्थसञ्चयः कृतस्तेनात्र दह्यामि ये भुक्तास्तेऽन्यतो गताः क्षतपापं मया भुक्तं अन्यैस्तत्कर्म सञ्चितं दह्यामि एकोऽहमत्यन्तं गतास्ते फलभोगिनः यन्ममत्वाभिभूतेन मया पापमुपार्जितं न तदन्यस्य कस्यापि केवलं मम दुष्कृतम् अन्तर्दुःखेन दग्धोऽहं बहिर्दह्यामि भावयन् तावद्दुःखं न वाभंतु पापमेकं द्विधा स्थितम् कुरुत्तस्मात् समुद्धारं पश्यस्य मृतसागरं तव येनाहमहालात् प्राप्नुयां मुनिसत्तमा तव येनाहमम् आह्लादं प्राप्नुयां मुनिसत्तमा विपीत उवाच अल्पकालिक उद्धारे तव पश्यामि संशयं प्रक्षीणं पापमेतावत् सुवृत्तं चास्ति ते परं प्रतीते दशमे जन्मन्यच्युताराधनेच्छय सुकर्म जयदभद्र द्वादशीं समोपोषितः न च तस्य प्रसादेन पापमत्यन्तदुर्जयम्
अल्पैरहोभिः संक्षीण मामपात्रे यथा जलं गतं पापमयं हस्याः प्रभावोऽत्यन्तदुर्लभः नाशं पापस्य कुरुते जयं सुकृतकर्मणः सकृत्कर्मप्रदहेश ततो वै द्वादशी स्मृता यथैतद्वदतार्तेन भवता परिदेवितं तमोवाचात्र सन्देहो मम तापाय देवकीम् पापमत्र कृतं प्रीत्य भद्रतापाय जायते आह्लादाय तथा पुण्यम् इह पुण्यकृतां नृणाम् शिरभद्रं समाश्वास्य यया वित्तं महामुनिः सोऽप्यल्पेनैव कालेन ततो मोक्षमवाप्तवान् उपवास प्रभावश्च कथितस्ते नरोत्तम येनाल्पैरेव दिवसैर्भूरि पापं क्षयं गतम् तस्मान्नरेण पुण्याय यतितव्यं न पातकम् उपवासाश्च कर्तव्याः सदैवात्मैतैषिणाम् युधिष्ठिरोवाच अथैतत् कष्टपापानां विपाको नरकस्थितैः पुरुषैर्भुज्यते शश्वतं मोक्षं वद सत्तम श्रीकृष्णोवाच जया समेत पुरुषाः सदा सुकृतकर्मणः जया सा द्वादशी शस्ता नृणां सुकृतकर्मणां फाल्गुनामलपक्षस्य एकादश्यामुपोषितः द्वादश्यां तु द्विजश्रेष्ठ पूजयेन्मधुसूदनम् एकादश्यां समुत्तिष्ठन् विष्णोर्नामानुकीर्तयन् पूजायां वासुदेवस्य भुञ्जीत सुसमाहितः कामं क्रोधं च लोभं च मदं मोहं च वर्जयेत् द्रोहादीन् वर्जयेत् दोषान् सर्वान् धनमदोद्भवान् भाययेत् विष्णुभक्तश्च संसारे सारतां तथा एवं भावितचित्तेन प्राणिनां हितमिच्छत नमो नारायणायेति वक्तव्यं स्वपतानिशि तथैव कुर्याद् द्वादश्यां नाम्ना क्षुत्पारणं नृप सौवर्णताम्रपात्राणि मृण्मयान्यपि पाण्डव यवपात्राणि पूर्वं तु दद्यान्मासचतुष्टयम् आषाढादि द्वितीयं तु पारयेच्च महामते तत्रापि घृतपात्राणि दद्याच्छ्रद्धासमन्वितः कार्तिकादिषु मासेषु माघां तेषु तथा तिलान् विप्राय दद्यात् पात्रं तु प्रतिमासमुपोषितः नामत्र यमशेषेण मासि मासि दिनद्वयं तथैवोच्चारयन् दद्यान् मासि मासि यवादिकं प्रणम्य च हृषिकेशं कृतपूज प्रसादयेत् विष्णो नमस्ते जगति प्रसोत्रे श्रीवासुदेवाय नमो नमस्ते नारायणाख्य प्रणतैर्विचिन्त्यः करोतु मां शाश्वत पुण्यराशिं
प्रसीद पुण्यं जयमेति विष्णो श्रीवासुदेवर्धेमुपैतपुण्यम् प्रयातु वा शेषमथो विनाशं मातेऽङ्घ्रिपद्मादितरत्र मे मतिः विष्णुपुण्याद्भवो मेस्तु वासुदेवास्तु मे शुभम् नारायणोऽस्तु धर्मो जहि पापमशेषतः नारायणोऽस्तु धर्मो जहि पापमशेषतः अनेकजन्मजनितं बाल्ययौवनवार्धक्ये पुण्यं विवृद्धिमायातो यातु पापं च संक्षयम् आकाशादिषु शब्दादो श्रोत्रादो महदादिषु प्रकृतौ पुरुषे चैव ब्रह्मण्यपि च स प्रभुः यथैक एव धर्मात्मा वासुदेवो व्यवस्थितः तेन सत्येन पापं मे नरकार्तिप्रदं क्षयम् प्रयातो सुकृतस्यास्तो ममानो दिव संजयः पापस्य हानि पुण्यस्य वृद्धिर्मेस्तुत्तमोत्तमा एवमुच्चार्य विप्राय दद्यात् यत्कथितं तव भुञ्जीत कृतकृत्यस्तु पारणे गते पारणान्ते तु देवेश प्रीणनं शक्तितो नृप कुर्वीताखिल पाखण्डैरालापं च विवर्जयेत् एवं संवत्सरस्यान्ते काञ्चनीं प्रतीमां हरेः पूजयित्वा वस्त्रपुष्पैर्घृतपात्रेण संयुतैः गां सवत्सां च विप्राय दद्याच्छ्रद्धा समन्वितः विलम्बितं च यत्पूर्वं देवानन्यान् भजेद्यदि तस्मिन् निदातव्यं भोजने चानिवारितम् इत्येषा कथिता पुण्या सुकृतस्य जयावह द्वादशी नरकं पार्थ यामुपोष्य न पश्यति नाग्नयो न च शस्त्राणि न च लोहमुखखगाः नारकास्तं प्रबाधन्ते मतिर्यस्य जनार्दने नामोच्चारणमात्रेण विष्णोक्षेणाघसञ्चयः भवत्यगविनाशश्च नरके पतनं कुतः नमो नारायण हरे वासुदेवेति कीर्तयन् नयाति नरकं मर्त्यः संक्षीणशेषपातकः तस्मात् पाखण्डी संसर्गं कुर्वन् द्वादशीमिमाम् उपोष्य पुण्योपचये नयाति नरकं नरः पापं क्षिणोति सुकृतस्य करोति वृद्धिं प्रयच्छति नियच्छति सर्वदोषान् यद्वादशीह सुकृतातिहिता च लोके कस्मान्तामुपवसन्ति विमूढचित्ताः कस्मान्तामुपवसन्ति विमूढचित्ताः इति श्रीभविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे सुकृत द्वादशी व्रत वर्णनं नाम 82तमोऽध्यायः।